नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अस्य अध्यायस्य सूत्राणि मौखिकाभ्यासः सूत्राणि पठामः। एतत्तु स्मर्तव्यं, पूर्वतन अध्यायानाम् अंशाः न विस्मरणीयाः, तेषामपि आवर्तनं करणीयं, तदा एव स्मरणे तिष्ठन्ति। पठामः। इको यणचि एचो यवायावः वान्तो हि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृतिधातौ वासुप्यापिशलेः औतोंशसोः एङि पररूपम् ओमाङोश्च उस्यपदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडिते डाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसि ङसोश्च ऋत उत् ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हषि च। अत्र कैश्चित् पृष्टं नित्यमाम्रेडिते डाचि इत्येतत् सूत्रं केषुचित् सूत्रपाठेषु इदं न दीयते। क्लेशः नास्ति, यत्र पाठान्तरम् इति किञ्चित् विद्यते, वयं तु एतं पाठम् अनुसृत्य पठामः। मौखिकाभ्यासस्य ध्वनिमुद्रणे तत्रापि पारायणे इदं सूत्रं कथञ्चित् लुप्तमासीत्, तदपि योजितमस्ति। अतः यैः पूर्वमेव डौन्लोड् कृतं पुनः एतदपि अवरोप्य अभ्यासं कुर्वन्तु। अस्य अध्यायस्य करपत्रं मया अचिरादेव प्रेषितं, क्षन्तव्याहं पूर्वं प्रेषयितुं न शक्तवती। अतः यैः न प्राप्तं वर्गानन्तरम् ईमेल् मध्ये अस्ति, एवं कोर्स् पेज् जालस्थाने अपि तृतीयाध्यायस्य मध्ये स्थापितमस्ति PDF रूपेण। अत्र अध्यायः तृतीयाध्यायः इति यः पाठः विद्यते तत्रैव सर्वमपि अस्ति, अतः कृपया उपयोगं कुर्वन्तु। सो यदि लेखितुमिच्छन्ति तत्रैव प्रिण्टौट् स्वीकृत्य भवतां टिप्पणीमपि लेखितुमिच्छन्ति तर्हि वित् नोट् स्पेस् इति यदस्ति तस्य उपयोगं कुर्वन्तु। तन्नापेक्ष्यते चेत् केवलं स्लैड्स् एव सन्ति, अथवा अभ्यासाः अपि पृथक् दत्ताः सन्ति। यदिच्छन्ति तस्य उपयोगं कर्तुमर्हन्ति। अद्य तृतीयाध्यायस्य प्रथमः भागः। तृतीयाध्यायः वस्तुतः इदानीम् अस्माभिः संज्ञाप्रकरणं समाप्तं ग्रन्थे। इतः परम् अग्रे सन्धिप्रकरणं प्रवेष्टव्यमस्ति। तत्र मध्ये खण्डद्वयं पीठिकारूपेण भवति। अद्य सन्धिषु पारिभाषिकपदानि। यदा वयं सन्धीनाम् अध्ययनं कुर्मः
तत्र कानिचन पदानि ज्ञातव्यानि भवन्ति, तेषां कः अर्थः इति तद्विषये अद्य किञ्चित् वक्तुमिच्छामि। मुख्यतः अत्र त्रीणि पदानि विद्यन्ते: संहिता, सन्धिः, सन्धिकार्यम् इत्येवं त्रेधा व्यवहारः क्रियते। तत्र कदाचित् परस्परं भ्रमः भवति, अतः कः भेदः तत्र इति ज्ञातव्यम्। संहिता शब्दस्य विषये तु अस्माभिः पूर्वमेव अधीतं संज्ञाप्रकरणे परस्सन्निकर्षः संहिता इति। वर्णानाम् उच्चारणकाले परस्परं सामीप्यं यद्भवति, अत्यन्तं सामीप्यम्, अर्धमात्राकालादपि न्यूनं सामीप्यं, तस्य संहिता इति नाम दीयते। संहिता अस्ति चेत् सन्धेः अवकाशः। संहिता इति सन्धीनां प्री रिक्विसिट् इति वक्तुं शक्यते। संहिता सन्धिः इति समानं न, किन्तु यत्र संहिता अस्ति, अर्थात् यत्र वर्णयोः अथवा वर्णानां परस्परं सामीप्येन उच्चारणं क्रियते, तत्र सन्धिः भवितुम् अर्हति। यदि संहिता एव नास्ति, वर्णाः सान्निध्येन न उच्चार्यन्ते, तदा तु सन्धेः अवकाशः न भवति इति सामान्यं ज्ञानम्। संहितायां सत्याम् एव सन्धेः अवकाशः। संहिता नाम सामीप्यं, वर्णयोः यदा सामीप्यम् अस्ति तदा सन्धिः भवितुम् अर्हति, सन्धिः भवत्येव इति न। संहिता अस्ति चेत् सर्वत्र सन्धिः भवति इत्यर्थः न। वयं यत्किमपि वदामः, रामः इति वदामि, तत्र रेफस्य आकारस्य मकारस्य संहिता अस्त्येव। संहिता अस्ति चेत् सन्धिः भवेदेव इति नास्ति। संहिता अस्ति चेत् तत्र विशिष्टाः नियमाः सन्ति चेत् तदा सन्धिः भवितुम् अर्हति इति तात्पर्यम्। तर्हि सन्धिः नाम किम् इति अग्रिमः प्रश्नः। संहितायां सत्यां वर्णविकारः अथवा वर्णव्यत्ययः सन्धिः इत्युच्यते। विकारः व्यत्ययः इति समानार्थकं, चेञ्ज् इत्येव अर्थः। यद्यपि विकारशब्दस्य सामान्यभाषायां कश्चित् किं सम्यक् आसीत् तत् सम्यक् न भवति इत्येवं अर्थः कदाचित् भाति। वस्तुतः संस्कृते तथा अर्थः नास्ति। विकारः नाम परिवर्तनं, व्यत्ययः इत्येव अर्थः। कः वर्णविकारः इति किञ्चित् पश्यामः चेत्, गृहम् अस्ति इति पदद्वयमस्ति। गृहमस्ति इत्यस्ति, अत्र सन्धिः अस्ति वा? वर्णविकारः अत्र म इत्यस्ति, अ इत्यस्ति, अत्र तु म इत्यस्ति। तर्हि अत्र सन्धिः अस्ति वा इति प्रश्नः। तत्र वर्णविकारः इति उच्यते, तत्तु लेखने न। वर्णः इति श्रुतिः। So when we talk in grammar, it is not about writing. कुत्रापि तत् सर्वदा मनसि भवेत्। यदा शब्दानां विषये, वर्णानां विषये वयं वदामः, सर्वत्रापि ध्वनिः एव अभिप्रेतः, न तु लेखनशैली। यतोहि अत्र यद्यपि भिन्नं भिन्नम् इव दृश्यते, विशिष्य देवनागरी लिप्या लिखामः चेत् तत्र भेदः इव दृश्यते, किन्तु वस्तुतः तत्र के वर्णाः सन्ति इति पश्यामः चेत् गकारः, ऋकारः, हकारः, अकारः, मकारः, अ, स, त, इ इत्येते वर्णाः अत्र सन्ति। अत्र पश्यामः चेत् अत्रापि ग, ऋ, ह, अ, म, अ, स, त, इ, तत्रापि मकारः, अकारः, मकारः, अकारः, वर्णविकारः अत्र नास्ति। म, अ
इति लेखनम् अत्र म इति संयोज्य लिखितमस्ति। अयं तु लेखनस्य एव विकारः, न तु वस्तुतः तत्र वर्णविकारः। There is no actual change in letters. अत एव यदि इदानीम् आङ्ग्लभाषया अथवा रोमन् ट्रान्स्लिटरेशन् इति यदुच्यते तत् लिखामः चेत् अत्रापि एम् ए इत्येव भवति, अत्रापि एम् ए इत्येव भवति। तत्र लिपिविशेषः न तु तत्र ध्वनिविकारः अस्ति। अतः अत्र वर्णविकारः नास्ति, सन्धिः अपि नास्ति। एतत्तु कृपया सम्यक् अवगच्छन्तु। सन्धिः कः? केवलं लेखने व्यत्ययं कृत्वा लिखामः चेत् तत्र सन्धिः इत्यर्थः न। तर्हि कुत्र सन्धिः अस्ति? गृहं गच्छ इति अस्ति, तत्र गृहं गच्छ मकारः अनुस्वारः, अत्र मकारः अस्ति, अत्र अनुस्वारः अस्ति। यद्यपि तयोः भेदः अत्यन्तं सूक्ष्मः, तथापि भेदः अस्ति। अत एव संज्ञाप्रकरणे वर्णानां विषये बहु विस्तरेण अस्माभिः पठितं। मकारः ओष्ठ्यवर्णः, अनुस्वारस्य तु केवलं नासिका एव स्थानं। तयोः मध्ये भेदः अस्ति। सः भेदः महान् वा भवतु, किञ्चित् सूक्ष्मः भेदः वा भवतु, अयं भिन्नः वर्णः मकारः, अनुस्वारः भिन्नः वर्णः। अतः वर्णविकारः अस्ति, इदं समानं न, वर्णभेदः अस्ति, अतः अत्र सन्धिः अपि अस्ति इति ज्ञातव्यम्। एवं च सन्धिः कः? वर्णविकारः। सः कदा भवति? संहितायां सत्याम् एव भवति। यदि गृहम् इत्युक्त्वा किञ्चित् विरामं दत्वा गच्छ इति वदामि चेत् तत्र सन्धेः अवकाशः नास्ति। गृहं गच्छ इति यदा संहितया उच्यते तत्र एव सन्धेः अवकाशः अस्ति। एवञ्च अत्र पदद्वयम् इदानीं ज्ञातं, संहिता एवं सन्धिः इति। अपरः एकः अंशः ज्ञातव्यः सन्धिविषये। सन्धिः इति वर्णकार्यं न तु पदकार्यम्। अत्र भेदः अस्ति। वर्णकार्यम् इत्युक्ते तत्र वर्णस्य एव परिवर्तनं भवति, पदस्य परिवर्तनं नास्ति। पदं नाम किं? सुप्तिङन्तं पदं, तत् जानीमः। तत्र सन्धिं कर्तुं तत्र पदं भवेत् अथवा तस्य अर्थः भवेत् इति कापि अपेक्षा नास्ति। सन्धिः एकस्यैव पदस्य अन्तः अपि भवति। यथा पावकः इति एकं पदम्, अग्निः इत्यर्थः, तत्र मध्ये पौ अक इत्यस्ति चेत् पाव अक, पावकः इति सन्धिः भवति। कुर्वन्ति इति एकमेव पदं, तिङन्तं, पावकः इति सुबन्तं, कुर्वन्ति इति तिङन्तं, एकमेव पदम्। एकस्य पदस्य अन्तः ये वर्णाः सन्ति, कुरु अन्ति, उकारः अकारः, तत्र सन्धिः यण् सन्धिः भवति चेत् कुर्वन्ति इति भवति। भिन्नयोः पदयोः मध्ये पृथक् पृथक् पदमस्ति चेत् तत्रापि सन्धिः भवति, समानरीत्या भवति। यथा अत्र औ अ इत्यस्ति, तौ अत्र तावत्र, पौ अकः पावकः, तौ अत्र तावत्र। अत्र तौ इति भिन्नं पदम्, अत्र इति भिन्नं पदम्। मधु अस्ति, मधु इति भिन्नं पदम्, अस्ति इति भिन्नं पदम्। यथा कुरु अन्ति इत्यत्र सन्धिः कुर्वन्ति, एवं मधु अस्ति इत्यत्र मध्वस्ति इति भवति। एकस्य पदस्य अन्तः अपि भवति, भिन्नं भिन्नं पदं चेत् तन्मध्ये अपि भवति। तत्र वर्णाः एव मुख्यं पात्रं वहन्ति। औकारः अस्ति वा,
अग्रे अकारः अस्ति वा तर्हि सन्धिः भवति। वस्तुतः पदं भवेत् इत्यपि अपेक्षा नास्ति। केवलम् औकारः अकारः अस्ति चेत् आव इति भवति। केवलम् उकारः अकारः अस्ति चेत् व इति भवति। सन्धिनिमित्तम् अर्थस्य अपेक्षा नास्ति। सन्धिः सर्वत्र भवति। किन्तु तत्र वस्तुतः यदा भाषां पठामः तत्र किं पदमस्ति सन्धि विभागवेलायाम् अस्माभिः अर्थः ज्ञायते चेत् विभागं कर्तुं सरलतया शक्नुमः। नो चेत् तत्र क्लेशः भवति। किन्तु सन्धिः इत्यस्य for a sandhi to happen it does not require words, it does not require meaning, it just requires letters. अत एव वर्णकार्यम् इत्युच्यते। कदाचित्तु एतदस्ति केचित् सन्धयः पदान्ते एव भवन्ति, केचित् सन्धयः अपदान्ते एव भवन्ति. So there can be a condition for a particular sandhi. A specific sandhi can happen only in padanta. It cannot happen in between a word. Or there can be sandhis which have a specific condition. But unless a specific condition is mentioned, तथा विशिष्टः नियमः नास्ति चेत् सन्धिः वर्णयोरेव भवति इति सामान्यं ज्ञानम्। अत्र अकः इति पदं न वा न पदम्। अक इज अ प्रत्यय। वस्तुतः पौ पू इति धातुः, अक इति प्रत्ययः, पावकः इत्येव पदम्। सो एकमेव पदं। पावकः इति सर्वं यदा योजयामः तदा एव पदं भवति। पौ अक इति यदा अस्ति तत्र पौ इति पदं न, अक इत्यपि पदं न, तथापि सन्धिः भवति। and तौ अत्र इति तौ इति भिन्नं पदम्, अत्र इति भिन्नं पदं तत्रापि भवति। सन्धिः वर्णकार्यं न पदकार्यम्। Is sandhikaryam same as varnakaryam? Sandhikarya is a varnakarya. Yes. As in, it is a change in letters. It does not change the pada. Tavatra ityatra kati padani santi iti chet padadvayam asti ityeva uttaram. Tavatra iti drashtum tatra ekameva drishyate chedapi तौ इति एकं सुबन्तं तत् भिन्नं पदम्, अत्र इति एकं सुबन्तं तत् भिन्नं पदम्। मध्वस्ति इत्यत्र कति पदानि सन्ति? पदद्वयम् अस्ति। मधु इति एकं पदम्, अस्ति इति अपरं पदम्। तत्र मधु अस्ति। सन्धि does not change the pada property. पदं नाम किं? सुबन्तं तिङन्तं पदम्। तत् सन्धिं कुर्मः वा सन्धिं न कुर्मः वा तत्र पदत्वं तु तथैव तिष्ठति। सन्धिः समासः इत्येतयोः भेदः बहुभिः न ज्ञायते। अत्यन्तं मुख्यः अंशः व्याकरणे। यदि तत्र सन्देहः अस्ति सन्धि समासयोः कः भेदः इति, मया पूर्वं कोविदवर्गः पाठितः। तत्र आदौ पीठिकारूपेण समासः सन्धिः एतयोः कः भेदः इति सोदाहरणम् उक्तमस्ति। यदि कुत्रापि ईषदपि सन्देहः अस्ति कृपया पश्यन्तु। इट्स् अ वेरी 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 इम्पोर्टेंट आस्पेक्ट ऑफ ग्रामर। सन्धिः समासः, सन्धिः वर्णकार्यं, समासः पदकार्यं, तयोः महान् भेदः अस्ति। अतः यदि सन्देहः अस्ति तर्हि कृपया तत्र पश्यन्तु। संहिता सन्धिः इति अंशद्वयम् इदानीम् अवगतम्। सन्धिकार्यम् इत्यस्ति। तत्र सन्धिकार्यम् इत्युक्ते वस्तुतः सन्धिः सन्धिकार्यम् एतयोः भेदः नास्ति। सन्धिः नाम विकारः। सन्धिकार्यम् इति विशिष्य यदा वदामः कीदृशः सः विकारः इति विशिष्य उच्यते। अर्थात संधि कार्यम द मॉडिफिकेशन और द चेंज इन लेटर तत्र त्रेधा भवितुम् अर्हति। आदेशः, आगमः, लोपः
इति। एतत् त्रिविधम् एव परिवर्तनं वर्णेषु सम्भवति। वर्णः परिवर्तते इत्युक्ते किं भवति? एकः वर्णः आसीत्, तत्र अन्यः कश्चित् वर्णः भवति, अथवा एषः वर्णः अस्ति, नूतनस्य वर्णस्य योजनं भवति, अथवा विद्यमानः वर्णः अदृश्यतां गच्छति। एवम् एतत् परिवर्तनं, सन्धिः इत्युक्ते विकारः अथवा परिवर्तनम् इति यद्वदामः, तत् परिवर्तनं त्रिविधं भवितुमर्हति। आदेशः, आगमः, लोपः इति। आदेशः इत्युक्ते वर्णस्य वर्णसमुदायस्य वा स्थाने अन्यः वर्णः वर्णसमुदायः। सो पूर्वं कश्चित् वर्णः आसीत्, तस्य स्थाने अन्यः आगच्छति। पुरातनं विद्यमानः वर्णः इदानीं न भवति, तत् स्थाने अन्यः कश्चित् वर्णः भवति। सः आदेशः इत्युच्यते। आगमः इति तु स्थितानां वर्णानां मध्ये नूतनस्य वर्णस्य अथवा वर्णसमुदायस्य योजनम्। इट् कैन् आल्वेस् बी सिंगल लेटर आल् मल्टिपल लेटर्स्। वर्णसमुदायः इत्युक्ते ग्रूप ऑफ लेटर्स्। एकः एव वर्णः वा बहवः वर्णाः वा, as a group also you can have an adesha or agama or as a single letter. तत्र आदेश आगमयोः भेदं बोधयितुं सामान्य व्यवहारे वदन्ति शत्रुवदादेशः मित्रवदागमः। मित्रम्, अस्माकं कश्चित् मित्रम् अस्ति चेत्, गृहम् आगच्छति चेत् किं करोति? वयं सर्वे गृहे तिष्ठामः, मित्रमपि अस्माभिः सह किञ्चित् कालं तिष्ठति, सन्तोषम् अनुभूय गच्छति। एवं मित्रम् इत्युक्ते अस्माकं गृहम् आगत्य अस्माभिः सह एव तिष्ठति। तादृशः आगमः। पूर्वं ये वर्णाः आसन् ते सर्वे वर्णाः तिष्ठन्ति, कश्चित् नूतनः वर्णः आगच्छति। आदेशः इत्युक्ते तु शत्रुवत्। शत्रुः आगत्य अस्माकं गृहम् आक्रामति चेत् अस्मान् बहिः प्रेषयित्वा सः एव गृहे तिष्ठति। अतः शत्रुवद् आदेशः। पुरातनं वर्णं सम्प्रेष्य तस्य स्थाने नूतनः वर्णः तिष्ठति चेत् सः आदेशः। विद्यमानैः वर्णैः सह नूतनवर्णः तिष्ठति चेत् सः आगमः। लोपस्तु ज्ञायते, अदर्शनं लोपः। विद्यमानस्य वर्णस्य समुदायस्य वा अदर्शनं लोपः इत्युच्यते। उदाहरणानि पश्यामः। प्रायः सरलमेव। सुधी उपास्यः। अग्रे प्रायः अस्मिन् अध्याये बहुवारं सुध्युपास्यं पश्यामः। अत्र ईकारः अस्ति, सुधी उपास्यः। ईकारः उकारः। तत्र ईकारस्य स्थाने यकारः अस्ति, सः आदेशः। किमर्थं? पूर्वं विद्यमानः ईकारः इदानीं न दृश्यते, तस्य स्थाने यकारः दृश्यते, श्रूयते। सुध्युपास्यः। अतः ईकारस्य यकारः आदेशः अस्ति। सुध्युपास्यः इति रूपं भवति। अर्थः कः इति इदानीं चिन्ता मास्तु, अग्रे पुनः पठामः। एवमेव रमा ईशः इत्यस्ति। आकारः ईकारः अस्ति। तत्र आकार ईकारयोः उभयोः स्थाने एकारः श्रूयते। पूर्वं रम इत्यस्ति, शः इत्यस्ति। पूर्वम् आकारः ईकारः आसीत्, तयोः स्थाने इदानीम् एकारः अस्ति। एषः आदेशः इत्युच्यते। एकस्य वर्णस्य आदेशः भवितुमर्हति, अथवा बहूनां, द्वयोः बहूनां वा वर्णानाम् आदेशः भवितुमर्हति। आगमः इति चेत् सन् अच्युतः। नकारः अकारः। तत्र यदा सन्धिः भवति तत्र
नूतनः नकारः अस्ति। पूर्वं विद्यमानः नकारः अस्ति, पूर्वं विद्यमानः अकारः अपि अस्ति, मध्ये अन्यः नूतनः वर्णः दृश्यते। सन्नच्युतः इति सः आगमः इत्युच्यते। एवमेव प्राङ् षष्ठः इत्यस्ति चेत् ङकारः षकारः तयोः मध्ये नूतनः ककारः आगमः भवति। पूर्वं विद्यमानः ङकारः अस्ति, षकारः अस्ति, ककारस्य आगमः। प्राङ्क् षष्ठः इति रूपं भवति। हरय् एहि इति पदद्वयं। हरय् एहि, यकारः अस्ति, एकारः अस्ति, अग्रे यकारः न दृश्यते। अदर्शनं लोपः। यकारस्य लोपे कृते हर एहि, हर अस्ति, एहि अस्ति, यकारः न दृश्यते, अतः यकारस्य लोपः अत्र जातः। एवं च आदेशः, आगमः, लोपः इति त्रिविधानि सन्धिकार्याणि भवन्ति। वयं यं कमपि सन्धिं स्वीकुर्मः सः एतेषु त्रिषु एव अन्तर्भवति। वस्तुतः यदा वयं सन्धेः नाम इति वदामः, यथा यण् सन्धिः इत्युक्ते किं, तत्र यण् यवरल एषः वर्णः आदेशरूपेण भवति। एवं जष्ट्वसन्धिः इति वदामः, तत्र जश् इति वर्णः आदेशरूपेण भवति। सामान्यतः आदेशसन्धिषु यत्र सन्धिः, सन्धिकार्यम् आदेशरूपेण भवति, तत्र सन्धेः नाम आदेशः एव भवति। यण् सन्धिः इत्युक्ते यण् आदेशः, गुणसन्धिः इत्युक्ते गुणः आदेशः, वृद्धिसन्धिः इत्युक्ते वृद्धिः आदेशः। यत्र तु आगमः लोपः वा अस्ति तत्र सन्धिनाम्नि एव वयं तद् योजयामः। यथा ङमुडागमसन्धिः, तुगागमसन्धिः, तुक् सन्धिः इति वक्तुं शक्यते, युक्तमेव। विशिष्य आगमः अस्ति इति बोधयितुं तत्र तुगागमसन्धिः, ङमुडागमसन्धिः इत्युच्यते। अथवा लोपः, लोपः वस्तुतः सन्धिषु अस्ति, तत्र विसर्गलोपसन्धिः एव प्रसिद्धः अस्ति। यत्र कश्चित् विशेषः अस्ति तदग्रे जानीमः। किन्तु सन्धिः सन्धिकार्यम् इत्येतयोः वस्तुतः भेदः नास्ति। सन्धिः अथवा सन्धिकार्यम् इत्युक्ते वर्णविकारः, सः त्रिविधः, आदेशः, आगमः, लोपः इति भवति। किन्तु लोके प्रसिद्धिः सन्धिः इत्युक्ते यत्र नाम अस्ति, यण् सन्धिः, सवर्णदीर्घसन्धिः इति, तत्र आदेशस्य, आगमस्य, लोपस्य नाम एव दत्तमस्ति, केवलं ते एव सन्धयः न। So as we move later, we will see that what we study as actual sandhis, especially in the basic levels, are only a very small subset. Most of the Paninian operations fall into what we call sandhi, which means a varna vikara. Bahutra varna vikaraha kriyate, sarvatra sandhihi iti nama kadachit na diyate. Evancha इदानीम् अस्माभिः त्रीणि पदानि ज्ञातानि। आदेशः, क्षम्यतां, संहिता, सन्धिः, सन्धिकार्यम् इति। संहिता सामीप्यं, so it is a prerequisite for sandhikarya or sandhi. So samhita is different, but sandhi and sandhikarya are the same. They are basically, we are referring to them by different names, किन्तु वस्तुतः समानम्। वर्णस्य किञ्चित् परिवर्तनं भवति इत्येव अर्थः। अत्र प्रश्नाः सन्ति चेत्
अत्र बहवः प्रश्नाः सन्ति, येषां प्रायः सर्वेषाम् उत्तरम् अग्रे भविष्यति। केषाञ्चन प्रश्नानां पूर्वमेव उत्तरं दत्तं। मकार अनुस्वारयोः भेदः इति बहुवारं मया प्रतिपादितं, कृपया तत्र पश्यन्तु कः भेदः इति। कः सन्धिः इत्यादि चिन्ता मास्तु। इदानीं यदुच्यते कृपया तत्र यण् सन्धिः वा यान्तवान्तादेशसन्धिः वा तदर्थमेव इदानीं प्रवृत्ताः, तस्य अध्ययनार्थमेव। अतः इदानीं यावद् वदामि तावद् अवगतं वा इति पश्यन्तु। तत्र क्लेशः अस्ति चेत् पृच्छन्तु। कः अर्थः, कः सन्धिः, किमर्थं सः आदेशः इत्यादि सर्वमपि अग्रे पठामः, चिन्ता मास्तु। वर्णसमुदायस्य किम् उदाहरणम् इति पृष्टं। तत्र दत्तं यथा रमा ईशः इत्यस्ति चेत् तत्र स्थानीद्वयमस्ति, आकारः ईकारः। द्वयोः वर्णयोः स्थाने एकः वर्णः एकारः दीयते, गणेशः रमेशः इत्यादि। अतः अत्र वर्णसमुदायस्य स्थाने एकः वर्णः आदेशः। कदाचित् किं भवति, यथा पौ अकः पावकः इत्यत्र पूर्वं केवलम् औकारः आसीत्, तस्य स्थाने इदानीम् आदेशः आव् इति वर्णद्वयम् आदेशः भवितुम् अर्हति। तत्र कोऽपि यथा सन्धेः नियमम् आश्रित्य भवितुम् अर्हति। आदेशः अपि एकः वर्णः, बहवः वर्णाः वा भवितुम् अर्हन्ति। एतदपि बहवः इत्युक्ते बहवः वर्णाः इति न, सामान्यतः द्वयोः, तदपेक्षया अधिकयोः न भवति, बहु विरलं भवति। गणेशः इति समासः नास्ति वा, तदेव मया उक्तम्। अहं पश्यामि, एतत् अपि प्रेषयामि। प्लीस्, इट् इस् वेरी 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 इम्पार्टेण्ट् for you to understand the difference between sandhi and samasa. Tatra समासः इत्येव वर्गः कश्चिदस्ति। तत्र आदौ एतदर्थमेव उक्तमस्ति। कृपया अहम् इदानीमेव दर्शयामि, लिङ्क् पृष्टं सन्धिसमासयोः भेदः इति प्रथमपाठे एव अस्ति। यस्य कस्यापि सः प्रश्नः अस्ति चेत्, गणेशः इत्यत्र सन्धिः वा समासः वा इति प्रश्नः अस्ति चेत् कृपया एतदेकवारं पश्यन्तु। यतोहि एतद् ज्ञात्वा एव लघुकौमुदीवर्गः प्रवेष्टव्यः इति पूर्वापेक्षा विद्यते। अस्मिन् वर्गे तस्य बोधनं क्लेशाय भवति। अस्तु, अग्रे इदानीं मूलः अंशः ज्ञातः। इदानीं संहितायाः विषये कश्चित् इतोपि अधिकाः केचन अंशाः ज्ञातव्याः। अस्माभिः एतावता तु केवलं संज्ञारूपेण संहिता ज्ञाता, परस्सन्निकर्षसंहिता इति। इदानीम् एतदपि ज्ञातं यत् संहिता सन्धेः प्रीरिक्विसिट्। संहिता अस्ति चेत् सन्धिः भवति इति। तत्र संहितायाम् इति अष्टाध्याय्यां त्रिषु स्थलेषु दृश्यते। संहितायाम् इति संहितायां सत्याम् इति किम् इत्यपि केनचित् पृष्टं। सति सप्तमी, तत्र स्त्रीलिङ्गे संहितायां सत्यां, यत्र संहिता अस्ति तत्र इत्यर्थः, अथवा संहितायां विषये इत्यपि अर्थः दीयते। सो when there is संहिता इति त्रयः संहिताधिकाराः अष्टाध्याय्यां दीयन्ते। षष्ठाध्याये प्रथमाध्याये संहितायाम् इत्यस्ति, एवं षष्ठाध्याये तृतीयपादे अस्ति, पुनः अष्टमाध्याये द्वितीयपादे अस्ति। संहितायां, सर्वत्र संहितायाम् इति दीयते। कः अर्थः? एते त्रयः अपि अधिकारसूत्राणि। अधिकारसूत्राणि इत्युक्ते इट्स् अ हेडिंग. So when there is samhita, there is a list of karyas which is given.
सो संहितायाम् इति अधिकारं दत्वा अत्र पश्यन्तु प्रथमः संहिताधिकारः तत्र 85 सूत्राणि व्याप्नोति. It extends across 85 sutras. तानि सर्वाणि सूत्राणि यत्र संहिता अस्ति तत्रैव प्रवर्तन्ते. अर्थात् तैः यद्यत् कार्यम् उच्यते तत्तु संहितायाः सत्त्वे एव भवति इत्यर्थः. तत्र कानि प्रथम संहिताधिकारे अच् सन्धि सूत्राणि. अच् सन्धिः नाम स्वरसन्धिः. अग्रे सन्धि प्रभेदानां विषये जानीमः. स्वरसन्धिसूत्राणि सर्वाणि अपि अत्रैव सन्ति. अत एव इदानीम् अस्माभिः मौखिकाभ्यासः इको एणचि सप्तसप्ततितमं सूत्रं तथा आरभ्य तस्यैव कश्चित् भागः अस्माभिः अधीयते. सर्वाणि अच् सन्धि सूत्राणि, प्रकृतिभावसूत्राणि, सुट् सूत्राणि. सुट् इति एकं कार्यं, सकारस्य आगमः क्रियते. प्रकृतिभावः सन्धेः अभावः. एतानि सर्वाणि सूत्राणि प्रथमे संहिताधिकारे सन्ति. अर्थात् संहिता अस्ति चेत् एतानि सर्वाणि कार्याणि भवन्ति. द्वितीयः संहिताधिकारः षष्ठाध्यायस्य तृतीयपादे अस्ति. तत्र 25 सूत्राणि यावत् अयम् अधिकारः अस्ति. तत्र दीर्घः विधीयते. This section is more applicable to Vedic usages. तत्र वेदेषु संहितापाठः पदपाठः इत्यस्ति. कदाचित् पद विभागं कृत्वा पठन्ति, कदाचित् संहितापाठः इति पूर्णं पठन्ति. तत्र अयं भेदः सामान्यतः दृश्यते. तत्र दीर्घः, so there is a lengthening of the vowel when there is samhita इति सामान्यतः उच्यते. अष्टमाध्याये यः संहिताधिकारः अस्ति तत्र 187 सूत्राणि सन्ति. सर्वे हल् सन्धयः अष्टमाध्याये विहिताः सन्ति. सो स्वरसन्धि विधानं षष्ठाध्याये प्रथमपादे अस्ति. हल् सन्धीनां व्यञ्जन परिवर्तनानां विधानं तु अष्टमाध्याये द्वितीयपादादारभ्य वस्तुतः तयोर्वावचि संहितायाम् इति द्वितीयपादस्य अन्तिमं सूत्रं. So the next sutra is 831. So the last two padas of the Ashtadhyayi are fully in the Samhitadhikara. So all these karyas come with a prerequisite of Samhita. They say if there is Samhita, then we can do these operations. Idanim संहिता अस्ति चेत् कार्यं भवति इति वदामः चेत् कुत्र संहिता अस्ति कुत्र नास्ति, इस् इट् ऑप्शनल इति प्रश्नः उदेति. यदा पाणिनिः वदति संहितायाम् एतानि कार्याणि भवन्ति, so he is saying if there is samhita you can perform these operations, you can change these letters. So does that mean it is an option? How do I know where there is samhita, where there is no samhita? Kutra samhita asti, kutra nasti iti katham jnayate iti chet tatra eka prasiddha karika vidyate. Samhitaika pade nitya, nitya dhatupasargayoh, nitya samase, vakye tu sa vivaksham apekshate. Samhita nitya. Samhita is compulsory, where ekapade nitya, dhatu upasargayoh nitya, samase nitya. Trishu sthaleshu संहितायाः विषये अस्माकम् इच्छा न प्रवर्तते. तत्र संहिता सर्वदा भवति. अतः सन्धेः अवकाशः अस्ति चेत् सन्धिः निश्चयेन करणीयः. वाक्ये तु सा विवक्षाम् अपेक्षते. तत्र वाक्यम् इति यत्र भवति तत्र विवक्षाम् अपेक्ष्य संहिता भवति इति कारिकायाः अर्थः. यत्र संहिता नित्यं भवति अस्ति, संहिता अस्ति चेत् सन्धिः करणीयः. संहिता नास्ति चेत् सन्धिः न भवति. कुत्र संहिता अस्ति इति चेत्
त्रिषु स्थलेषु संहिता नित्या भवति, which means samhita is compulsory if there is the option for sandhi. If the conditions for some sandhi are satisfied, we have to apply the sandhi. It is not left to our option. Kutra iti chet tatra sthalatrayam uktam ekapade धातूपसर्गयोः समासे. एकपदं नाम एकमेव पदं. पूर्वमपि यद्दर्शितं पावकः इति एकमेव पदं, तस्य मध्ये ये वर्णाः सन्ति, पदस्य भिन्नाः वर्णाः, तेषां संहिता सर्वदा भवति. यथा राम इति प्रातिपदिकमस्ति, आत् इति सुप् प्रत्ययः अस्ति. वयं जानीमः सुबन्तः शब्दः, पदम् इत्युक्ते सुबन्तं तिङन्तम्. अत्र राम इति प्रातिपदिकम्, आत् इति प्रत्ययः, मिलित्वा रामात् इति एकं पदं, right? So because a subanta is a pada, ramat iti purnam ekam padam, tatra madhye rama ityasti at ityasti. अत्र अहम् अस्तु राम आत्, राम आत् अन्यः श्रेष्ठः नास्ति इति वक्तुं शक्नोमि वा? न. किमर्थम्? एकपदे विदिन् अ सिंगल वर्ड संहिता नित्या इत्युक्ते सन्धिः करणीयः एव. I can say किं राम आगच्छ इत्यस्ति चेत्, so if you have the word hey Rama, Rama is the Sambodhana Prathamanta, and there is a different word called agaccha. Rama, hey Rama, agaccha iti vakyam asti chet, or I should not have taken Rama agaccha. Astu. Chitta nasti. Rama, hey Rama, agaccha ityasti chet, atra Ramagaccha iti sandhihi kartumapi shakyate. राम आगच्छ इति पृथक् पृथक् अपि वक्तुं शक्यते. किन्तु राम आत् इति एकं पदं. किमर्थं पदं? सुबन्तं, सुप्रत्ययः अन्ते अस्ति इत्यतः इदम् एकं पदं. तत्र मध्ये अहं पृथक् पृथक् वक्तुं, संहिता भङ्गं कर्तुं न शक्नोमि. यू कैन नॉट ब्रेक संहिता विदिन् अ सिंगल वर्ड. अत्र आकारस्य आकारे परे सन्धिः भवति. रामात् इत्येव शुद्धं, राम आत् इति मध्ये संहिता भङ्गः नानुमन्यते. अयमेव अर्थः संहिता नित्या इत्यस्य. कः अर्थः? सन्धेः अवकाशः अस्ति चेत् सन्धिः करणीयः एव. So neither संहिता nor सन्धि is optional if it is एकपद. संहिता एकपदे नित्या. द्वितीयमस्ति नित्या धातु उपसर्गयोः. धातुः उपसर्गः. उपसर्गाः धातोः पूर्वं योज्यन्ते. प्र पर अपसम् इत्यादि धातोः अर्थं परिवर्तयन्ति उपसर्गाः. इदानीम् अत्र वस्तुतः उप इति भिन्नं पदम्, एति इति भिन्नं पदम्. एकपदं न. उपसर्गः सुबन्तपदम्, इट् इस् अन् अव्यय. धातुः इति तिङन्तपदम्. By dhatu I mean there is something after the dhatu. केवलः धातुः इति न, अत्र एति इति तिङन्तम् अस्ति. तत्र संहिता नित्या. उप एति इति पृथक् पृथक् वक्तुं न शक्यते. उपैति इत्येव साधु. धातु उपसर्गयोः मध्ये संहिता नित्या. सन्धिः अवश्यं करणीयः. So if you have the conditions for a sandhi, you have to do a sandhi. तृतीयमस्ति समासे. यत्र समासः कृतः अस्ति, समासः सर्वदा द्वयोः सुबन्तयोः भवति. So samasa is always between subantas. तत्र पूर्वपदं भवति, उत्तरपदं भवति.
तयोः मध्ये संहिता नित्या। अतः सन्धिः अवकाशः अस्ति चेत् निश्चयेन करणीयः। दैत्य अरिः गण ईशः इत्यादि पृथक् पृथक् वक्तुं न शक्यते। समासस्य अन्तर्गततया यत्र सन्धिः कर्तुं शक्यते तत्र करणीयः एव। संहितैकपदे नित्या, नित्या धातूपसर्गयोः, नित्या समासे। तर्हि कुत्र संहितायाः ऑप्शन विकल्पः वर्तते इति चेत् वाक्ये सा विवक्षाम् अपेक्षते। विवक्षा वक्तुः इच्छा विवक्षा। अहम् इदानीं वदामि तर्हि मम इच्छा भवति। इदानीमेव मया उक्तं मम इच्छा इति एकं वाक्यं। वाक्ये मम इति पृथक् पदम्, इच्छा इति पृथक् पदम्। तत्र एकपदं न, समासः नास्ति, धातु उपसर्गः नास्ति। इदानीं मया अत्र संहितायाः विवक्षा कर्तुं शक्यते। यदि संहितायाः विवक्षा अस्ति तदा ममेच्छा इति सन्धिः कर्तुं शक्यते। यदि संहितायाः विवक्षा नास्ति मम इच्छा इति पृथक् अपि वक्तुं शक्यते। एवं च वाक्ये वाक्यं नाम पदं पदं भिन्नं भिन्नं पदं। सो सुबन्तं वा तिङन्तं वा भवतु, समासभिन्नं धातूपसर्गभिन्नं भिन्नं भिन्नं पदमस्ति चेत् तन्मध्ये संहिता विवक्ष्यते चेत् सन्धिः भवति, संहिता न विवक्ष्यते चेत् सन्धिः न भवति। इट इज ऑप्शनल. Whose option? The person who is speaking. You cannot decide it whether I should do sandhi or not. It is my decision. If I want to tell them together with samhita, I can make a sandhi. Ityapi iti vaktum shakyate. Yadi aham samhitam na ichchami tada iti api iti prithak prithak kartum shakyate. So samhita asti chet sandhihi bhavati. संहिता नास्ति चेत् सन्धिः न भवति कुत्र वाक्ये. So the option is only between different sentences, different words in a sentence. In the other three cases, in ekapada, within a single word, धातूपसर्गयोः, between धातु and उपसर्ग, अथवा समासे पूर्वोत्तरपदयोः मध्ये, तत्र संहिता नित्या भवति। तत्र अस्माकम् इच्छा किमपि न करोति। अहम् इच्छामि वा न वा। यदि समासः कृतः तर्हि गणेशः इत्येव वक्तव्यम्। यदि समासः न क्रियते गणानाम् ईशः, गणस्य ईशः इति पृथक् पृथक् वक्तुं शक्यते। समासः कृतश्चेत् सन्धिः निश्चयेन करणीयः। गणेशः इत्येव शुद्धं रूपम् इति संहितायाः विषये ज्ञातव्यम्। अत एव बहुभिः तत्र समासलेखने विशिष्य बहुधा दोषः क्रियते। पृथक् पृथक् कृत्य लिख्यते, तत्तु नानुमन्यते। यदि समासः क्रियते तर्हि सन्धिं कृत्वा पूर्णस्य एव प्रयोगः करणीयः इति नियमः अस्ति भाषायां। वस्तुतः वाक्ये विवक्षा इति वदामः, किन्तु कुत्रापि शास्त्रग्रन्थे वा काव्यग्रन्थे वा संहितां विना अर्थात् सन्धिं विना प्रयोगः न भवति। वयं शास्त्रग्रन्थं वा पठामः, भाष्यं भगवद्गीताम्, अत्यन्तं न्यूनं, सो एक्स्ट्रीम्लि रेर्। even in a वाक्ये अपि अर्थात् पृथक् पृथक् पदानि सन्ति चेदपि संहिता सन्धिः एव संस्कृतस्य शैली। सन्धिं विना तत्र प्रयोगः केवलं सम्भाषणे व्यवहारे भवति। संस्कृतवाङ्मये तादृशाः प्रयोगाः अत्यन्तं विरलाः एव। केचन विद्वांसः तु अत एव एतदपि नाङ्गीकुर्युः विवक्षामाश्रित्य इति। किन्तु अस्ति, व्यवहारे अस्ति, इदं वैयाकरणैरपि अङ्गीकृतमस्ति इत्यतः वयं लिखामः वदामः। तत्र पृथक् पृथक् पदम् अस्ति चेत् यथेच्छं कर्तुं शक्नुमः।
एतद्विषये तु जागरूकैः भवितव्यम्। एकं पदं धातु उपसर्गौ अथवा समासश्चेत् तत्र सन्धिः निश्चयेन करणीयः। विवक्षा इत्यस्य वस्तुतः विग्रहः वक्तुम् इच्छा विवक्षा इत्येव। तत्र अर्थबोधनार्थमेव मया दत्तम्। अयं वस्तुतः विग्रहः न वक्तुम् इच्छति विवक्षति, तस्य भावः विवक्षा इत्येव। Samanam, there is no difference in the desire to speak. Of whom? Of the speaker. Okay. तत्र लेखकस्य इच्छा अपि भवति वा? भवति। भाषा इत्यतः वयं सर्वत्र विवक्षा इत्येव वदामः। तत्र भाषायां भाषणमेव प्रधानं, लेखने अपि समानमेव। एकः प्रश्नः, यदा पारायणं क्रियते रामायणादीनां तत्र पृथक् पृथक् पठितुं शक्यते वा इति प्रश्नः। व्याकरणरीत्या पृथक् पठितुं शक्यते, किन्तु सामान्यतः पारायणकाले संहितया एव पाठः क्रियते। So when I do, उदाहरणार्थं यदा यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः इति यदा छन्दोबद्धं पारायणं क्रियते तत्र संहिताभङ्गः न क्रियते, किन्तु तत्रापि अस्ति पादान्ते यतिः। तत्र छन्दोनियमाः अपि द्रष्टव्याः भवन्ति। पादान्ते यतिः इत्यस्ति, अतः यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः इति कर्तुं शक्यते, किन्तु यत्र योगेश्वरः कृष्णः इत्यादि पारायणकाले नोपयुज्यते. So it is preferred to do the sandhi. Without sandhi is very rare. अस्तु, इदानीम् अत्र कश्चित् अभ्यासः अस्ति, कृत्वा अग्रे प्रश्नाः सन्ति चेत् पश्यामः। समयः अपि अतीतः, क्षम्यताम्। प्रश्नाः सन्ति चेत् अहम् अग्रे उत्तरं दास्यामि। अद्यतन अभ्यासः कुत्र संहिता नित्या कुत्र विकल्पः। अत्र भागद्वयमस्ति अभ्यासे। प्रथमः अंशः संहिता कुत्र नित्या कुत्र विकल्पः। कुत्र नित्या, एकपदे नित्या, धातूपसर्गयोः नित्या, समासे नित्या। अतः ज्ञातव्यं कथं ज्ञायते इति कृपया मा पृच्छन्तु, यतोहि तदर्थमेव बहुभिः वस्तुतः अस्य वर्गस्य प्रवेशपरीक्षा इति यदा कृता बहुभिः पृष्टं किमर्थम् एवं वयमपि अध्येतुम् इच्छामः। किमर्थमिति चेत् एतदर्थम्, एतत् सर्वमपि ज्ञातव्यं, ज्ञातम् इति मत्वा एव अग्रे सूत्राणि पठितुं शक्यन्ते। यदि समासः न ज्ञायते, यदि धातुः उपसर्गः न ज्ञायते, भवति इति एकं पदम् इति न ज्ञायते चेत् अयम् अभ्यासः कर्तुं न शक्यते। तदर्थमेव तावत् ज्ञानम् अपेक्ष्यते इति उक्तम्। अत्र पश्यन्ति चेत् ज्ञायते। अत्र सन्धिः कृतः। कः सन्धिः इति विचारः मास्तु। डोंट वरी व्हाट इज द सन्धि। I am not asking you what is the सन्धि। प्रश्नद्वयमेव क्रियते। कुत्र संहिता नित्या कुत्र विकल्पः इति एकः प्रश्नः। सन्धि कार्यं कीदृशम् इत्युक्ते आदेशः वा आगमः वा लोपः वा इत्येव प्रश्नः। कः सन्धिः इति प्रश्नः न। सन्धि कार्यं कीदृशं, कथं ज्ञायते। अत्र वर्णान् लिखामः चेत् पूर्वं किमस्ति, भ ओ अ त इ। अत्र किमस्ति, भ अ व अ ति। तर्हि अयम् आदेशः। पूर्वम् ओकारः आसीत्, अत्र तु अव इति अस्ति, अतः अयम् आदेशः। तर्हि अत्र किम् उत्तरं, भो अति भवति। भवति इति तिङन्तम् एकपदम्। So the resultant is a single word. एकपदे संहिता नित्या। सन्धिकार्यं कीदृशं, सन्धिकार्यम् अत्र आदेशः इति उत्तरम्। ये वक्तुमिच्छन्ति हस्तमुन्नयन्तु। त्रयः प्रश्नाः शीघ्रं कृत्वा समापयामः।
श्रीगीता हरि ओम भगिनी जानन् प्लस अपि जानन् अपि अत्र एकपदं नास्ति जानन् शत्रुपदम् अस्ति अतः संहिता विकल्पेन कर्तुं शक्यते अत्र आगमः आगच्छति जानन् अत्र पुनः इन् इति आगमः सम्यक् इदं वाक्यम् इत्युक्ते पृथक् पृथक् पदद्वयम् इत्यर्थः संहिता विवक्षानुगुणं भवति विकल्पेन भवति आगमः पूर्वम् अत्र नकारः अकारः अत्र नकारद्वयम् अकारः अस्ति एकः नकारः नूतनतया योजितः अतः अयम् आगमः सम्यक् रमा रामचन्द्रन् हरि ओम नमस्कारः भगिनी नमस्ते हरि योगः येहि हरै येहि अत्र यकारस्य लोपः भूत्वा हर येहि इति भवति संहिता नित्यं भवति वा विकल्पेन भवति वा संहिता नित्यं भवति पृथक् पदं वा एकं कथं ज्ञायते How do we decide if samhita is compulsory or optional? It is compulsory if it is a single word, if it is dhatu upasarga, or if it is a samasa. Hare iti ekam padam kila. Ehi iti bhinnam padam. Bhinnam padam. Samasaha nasti, dhatu upasargaha api nasti. अतः संहिता विवक्षानुगुणं भवति अत्र कार्यद्वयं कृतमस्ति एकं तु यकारस्य लोपः ततः पूर्वं किं कृतम् हरे प्लस इ becomes harai सत्यम् एकारस्य अय इति अय इति कः सः आदेशः वा आगमः वा लोपः वा आदेशः आदेशः अय आदेशः आदेशः अतः इदं वाक्यं संहिता विवक्षानुगुणं भवति आदौ आदेशः एकारस्य स्थाने अय् इति आदेशः ततः यकारस्य लोपः कार्यद्वयमस्ति कुत्रापि एकः एव सन्धिः भवेत् इति नियमः नास्ति अग्रेपि पश्यामः so there can be a series of sandhis which happen in sequence अत्र आदौ आदेशः कृतः ततः लोपः कृतः अस्ति अन्तिमं गण ईशः गणेशः महालक्ष्मी भगिनी नमस्ते भगिनी एकपदं समासः संहिता नित्या आदेशः एकपदं वा समासः वा समासः गणस्य ईशः गणेशः अथवा गणानाम् ईशः गणेशः इति समासः तत्र संहिता नित्या अकार ईकारयोः स्थाने एकारः आदेशः कृतः सम्यक् इदमेव अस्ति तत्र प्रायः 10 पदानि दत्तानि सन्ति तत्र प्रथमं पदं न ज्ञायेत अहमेव वदामि गम्ला इति एकमेव पदं बहु विशिष्टः शब्दः सः तत्र एकं पदम् अतः संहिता नित्या इति स्वीकृत्य अग्रिमं कुर्वन्तु अस्तु
15 पदानि सन्ति तत् कुर्वन्तु अग्रे भानुवासरे अभ्यासचर्चा भवति सोमवासरे वर्गः अनुवर्तते येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्